श्रीमद्भागवत द्वादश स्कंधः अथ चतुर्थोऽध्यायः। श्रीशुक उवाच, कालस्ते परमाण्वादिर्द्विपरार्धावधिर्नृप कथितो युगमानञ्च शृणु कल्पलयावपि चतुर्युगसहस्रञ्च ब्रह्मणो दिनमुच्यते सकल्पो यत्र मनवश्चतुर्दशविशाम्पते तदन्ते प्रलयस्तावान् ब्राह्मी रात्रिरुदाहृता त्रयो लोका इमे तत्र कल्पन्ते प्रलयाय हि एष नैमित्तिकः प्रोक्तः प्रलयो यत्र विश्वसृक् शेतेनन्तासनो विश्वमात्मसात्कृत्य चात्मभुः द्विपरार्धे त्वतिक्रान्ते ब्रह्मणः परमेष्ठिनः तदा प्रकृतयः सप्त कल्पन्ते प्रलयाय वै एष प्राकृतिको राजन् प्रलयो यत्र लीयते आण्डकोशस्तु संघातो विघात उपसादिते पर्जन्यः शतवर्षाणि भूमौ राजन्न वर्षति तदा निरन्नेह्यन्योन्यं भक्षमाणः क्षुधार्दितः क्षयं यास्यन्ति शनकैः कालेनोपद्रुताः प्रजः सामुद्रं दैहिकं भौमं रसं सांवर्तको रविः रश्मिभिः पिबते घौरैः सर्वन्नैव विमुञ्चति ततः संवर्तको वह्निः सङ्कर्षेण मुखोत्थितः दहत्यनिलवेगोत्थः शून्यान् भूविवरानथ उपर्यधः समन्ताच्च शिखाभिर्वह्निः सूर्ययोः दह्यमानं विभात्यण्डं दग्धगोमयपिण्डवत् ततः प्रचण्डपवनो वर्षाणामधिकंशतम् परः संवर्तको वाति धूम्रं खंरजसावृतं ततो मेघकुलान्यङ्ग चित्रवर्णान्यनेकशः शतं वर्षाणि वर्षन्ति नदन्ति रभसस्वनैः तत एकोदकं विश्वं ब्रह्माण्डविवरान्तरं तदा भूमिर्गन्धगुणं ग्रसन्त्याप उदप्लवे ग्रस्तगन्धातु पृथिवी प्रलयत्वाय कल्पते अपांरसमथो तेजस्तालीयन्ते थनीरसः ग्रसते तेजसो रूपं वायुस्तद्रहितं तदा लीयते चानिले तेजो वायोः खं ग्रसते गुणं सवै विशति खंराजंस्ततश्च नभसो गुणं शब्दं ग्रसति भूतादिर्नभस्तमनुलीयते तैजसश्चेन्द्रियाण्यङ्गदेवान्वैकारिको गुणैः महान् ग्रसत्यहङ्कारं गुणः सत्त्वादयश्च तं ग्रसते व्याकृतं राजन् गुणान् कालेन चोदितं न तस्य कालावयवैः परिणामादयो गुणः अनाद्यनन्तमव्यक्तं नित्यं कारणमव्ययं न यत्र वाचो न मनो न सत्त्वं तमो रजो वा महदादयोमि न प्राणबुद्धीन्द्रियदेवता वा न सन्निवेशः खलु लोककल्पः न स्वप्नजाग्रन्न च तत्सुषुप्तं न खं जलं भूरनिलोऽग्निरर्कः संसुप्तवच्छून्यवदप्रतर्क्यं तन्मूलभूतं पदमामनन्ति लयः प्राकृतिको ह्येष पुरुषाव्यक्तयोर्यदा शक्तयः सम्प्रलीयन्ते विवशाः कालविद्रुतः बुद्धीन्द्रियार्थरूपेण ज्ञानं भाति तदाश्रयं दृश्यत्वाव्यतिरेकाभ्यामाद्यन्तवदवस्तु यत् दीपश्चक्षुश्च रूपञ्च ज्योतिषो न पृथग् भवेत् एवं धिः खानि मात्राश्च न स्युरन्यतमादृतात् बुद्धिर्जागरणं स्वप्नः सुषुप्तिरिति चोच्यते मायामात्रमिदं राजन्नानात्वं प्रत्यगात्मनि यथा जलधरा व्योम्नि भवन्ति न भवन्ति च ब्रह्मणीदं तथा विश्वमवयव्युदयाप्ययात् सत्यं ह्यवयवः प्रोक्तः सर्वावयविनामिह विनार्थेन प्रतीयेरन् पटस्येवाङ्गतन्तवः यत् सामान्य विशेषाभ्याम् उपलभ्येत स भ्रमः अन्योन्यापाश्रयात् सर्वमाद्यन्तवदवस्तु यत् विकारः ख्यायमानोऽपि प्रत्यगात्मानमन्तरा
न निरूप्योऽस्त्यणुरपि स्याच्चेच्चित्सम आत्मवत् न हि सत्यस्य नानात्वमविद्वान् यदि मन्यते नानात्वं छिद्रयोर्यद्वज्ज्योतिषोर्वातयोरिव यथा हिरण्यं बहुधा समीयते नृभिः क्रियाभिर्व्यवहारवर्त्मसु एवं वचोभिर्भगवान् अधोक्षजो व्याख्यायते लौकिकवैदिकैर्जनैः यथा घनोर्कप्रभवोर्कदर्शितो ह्यर्कांशभूतस्य च चक्षुषत्स्तमः एवं त्वहं ब्रह्मगुणस्तदीक्षितो ब्रह्मांशकस्यात्मन आत्मबन्धनः घनो यदार्कप्रभवो विदीर्यते चक्षुःस्वरूपं रविमीक्षते तदा यदा यहंकार उपाधिरात्मनो जिज्ञासया नश्यति तर्ह्यनुस्मरेत् यदैवमेतेन विवेकहेतिना मायामयाहंकरणात्मबन्धनं छित्त्वाच्युतात्मानुभवोऽवतिष्ठते तमाहुरात्यन्तिकमङ्गसंप्लवम् नित्यदा सर्वभूतानां ब्रह्मादीनां परन्तप उत्पत्तिप्रलयावेके सूक्ष्मज्ञाः सम्प्रचक्षते कालस्रोतो जवेनाशु ह्रियमाणस्य नित्यदा परिणामिनामवस्थाता जन्मप्रलयहेतवः अनाद्यन्तवतानेन कालेनेश्वरमूर्तिना अवस्थानैव दृश्यन्ते वियति ज्योतिषामिव नित्यो नैमित्तिकश्चैव तथा प्राकृतिकोलयः आत्यन्तिकश्च कथितः कालस्य गतिरीदृशी एताः कुरुश्रेष्ठजगद्विधातुर्नारायणस्याखिलसत्त्वधाम्नः लीलाकथास्ते कथितः समासतः कार्त्स्न्येन नाजोऽप्यभिधातुमीशः संसारसिन्धुमतिदुस्तरमुत्तितीर्षोर्नान्यः प्लवो भगवतः पुरुषोत्तमस्य लीलाकथारसनिषेवणमन्तरेण पुंसो भवेद् विविधदुःखदवार्दितस्य पुराणसंहितामेतां ऋषिर्नारायणो व्ययः नारदाय पुराप्राह कृष्णद्वैपायनाय सः स वै मह्यं महाराज भगवान् बादरायणः इमां भागवतीं प्रीतः संहितां वेदसंमिताम् एतां वक्ष्यत्यसौ सूत ऋषिभ्यो नैमिषालये दीर्घसत्रे कुरुश्रेष्ठ सम्पृष्टः शौनकादिभिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे चतुर्थोऽध्यायः श्रीकृष्णार्पणमस्तु।